परिर्गरति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः स गङ्गा सगया सेतुः सकाशी स च पुष्करम् गिह्वाग्रे वर्तते यस्या हरिचक्षरद्वयो वारणास्यां कुरुक्षेत्रे नैमिषारण्य एव च सत्कृतं तेन येनोक्तं हरिचक्षरद्वयं पृथिव्यां यानि तीर्थानि पुण्यन्यायतनानि च प्राप्तानि तानि येनोक्तम् हरिचक्षरद्वयं गवां कोटिसहस्राणि हेमकन्या च दत्तं शातेन येनोक्तौ हरिचक्षरद्वयौ ऋग्वेदोधयजुर्वेदः साममेधोऽप्यधर्मणः अधीतस्तेन येनोक्तं हरित्यक्षरद्वयम् अश्वमेधैर्महायज्ञैः ये वाजपेयशतैरपि इष्टं स्यात्तेन येनोक्तं बद्धपरिकरस्तेन मोक्षाय गमनं प्रती सकृदुच्चारितं येन हरिचक्षरद्वयौ हर्यष्टकमिदं पुण्यं प्रातरुद्धाय य पठेत् आयुष्यं बलमारोग्यं यशो वृद्धिश्रियावहम् प्रह्लादेन स्तोत्रं दुःखसागरशोषणं यः पटेत् स नरो याति तद्विष्णो परमौ पदम् हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः स गङ्गा सगया सेतुः सकाशी स च पुष्करम् गिह्वाग्रे वर्तते वारणास्यां कुरुक्षेत्रे नैमिषारण्य एव च सत्कृतं तेन येनोक्तम् हरित्यक्षरद्वयं पृथिव्यां यानि तीर्थानि पुण्यन्यायतनानि च प्राप्तानि तानि येनोक्तं हरित्यक्षरद्वयम् गवां कोटिसहस्राणि हेमकन्या शतानि च चा। दत्तं चात्तेन ये येनोक्तौ हरिच्यक्षरद्वयौ ऋग्वेदोधयजुर्वेदः सामवेदोऽप्यधर्मणः अधीतस्तेन येनोक्तौ हरिच्यक्षरद्वयम् अश्वमेधैर्महायज्ञैः वाजपेयशतैरपि इष्टं शात्तेन येनोक्तं हरित्यक्षरद्वयं बद्धपरिकरस्तेन मोक्षाय गमनं प्रती सकृदुच्चारितं येना हरिचक्षरद्वयौ हर्यष्टकमिदं पुण्यं प्रातरुद्धाय य पठेत् आयुष्यं बलमारोग्यं यशो वृद्धिश्रियावहौ प्रह्लादेन कृतं स्तोत्रं दुःखसागरशोषणम् यः स नरो याति तद्विष्णो परमौ पदम् हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः स गङ्गा सगया सेतुः सकाशी स च पुष्करम् गिह्वाग्रे वर्तते यस्या हरिचक्षरद्वयं वारणास्यां कुरुक्षेत्रे नैमिषारण्य एव च तेन येनोक्तम् हरिच्यक्षरद्वयं पृथिव्यां यानि तीर्थानि पुण्यन्यायतनानि च प्राप्तानि तानि येनोक्तम् हरित्यक्षरद्वयं गवां कोटिसहस्राणि हेमकन्याशतानि च दत्तं चाक्तेन येनोक्तौ हरिच्यक्षरद्वयम् ऋग्वेदोधयजुर्वेदः सामवेदोऽप्यधर्मणः अधीतस्तेन येनोक्तौ हरिच्यक्षरद्वयम् अश्वमेधैर्महायज्ञैः ये ये वाजपेयशतैरपि इष्टं स्यात्तेन येनोक्तं हरित्यक्षरद्वयं बद्धपरिकरस्तेन मोक्षाय गमनं प्रती सकृदुच्चारितं येन हरिचरद्वयम् हर्यष्टकमिदं पुण्यं प्रातरुद्धाय यः पठेत् आयुष्यं बलमारोग्यं यशोवृद्धिश्रियावहं प्रह्लादेन कृतं स्तोत्रं दुःखसागरशोषणं यः पठेत् स नरो याति तद्विष्णो परमौ पदम् हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः स गङ्गा सगया सेतुः सकाशी स च पुष्करम् ग्रे वर्तते यस्या हरिचक्षरद्वयो वारणास्यां कुरुक्षेत्रे नैमिषारण्य एव च सत्कृतं तेन येनोक्तं हरिचक्षरद्वयं पृथिव्यां यानि तीर्थानि पुण्यन्यायतनानि च प्राप्तानि तानि येनोक्तं हरिचक्षरद्वयं गवां कोटिसहस्राणि हेमकन्याशतानि च दत्तं शातेन येनोक्तम् हरिचक्षरद्वयम् ऋग्वेदोधयजुर्वेदः सामवेदोऽप्यधर्मणः अधीतस्तेन येनोक्तम् हरित्यक्षरद्वयम् अश्वमेधैर्महायज्ञैः ये ये वाजपेयशतैरपि इष्टं स्यात्तेन येनोक्तम् हरित्यक्षरद्वयम् बद्धपरिकरस्तेन मोक्षाय गमनं प्रती सकृदुच्चारितं येन हरिचक्षरद्वयं हर्यष्टकमिदं पुण्यं प्रातरुद्धाय य पठेत् आयुष्यं बलमारोग्यम् यशो वृद्धिश्रियावहं प्रह्लादेन कृतं स्तोत्रं दुःखसागरशोषणं यः पठेत् स नरो याति तद्विष्णो परमौ पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः स गङ्गा सगया सेतुः सकाशी स च पुष्करम् गिह्वाग्रे वर्तते यस्या वारणास्यां कुरुक्षेत्रे नैमिषारण्य एव च सत्कृतं तेन येनोक्तम् पृथिव्यां यानि तीर्थानि पुण्यन्यायतनानि च प्राप्तानि तानि येनोक्तम् हरिचक्षरद्वयं गवां कोटिसहस्राणि हेमकन्या च दत्तं शातेन येनोक्तौ हरिचक्षरद्वयौ ऋग्वेदोधयजुर्वेदः सामवेदोऽप्यधर्मणः अधीतस्तेन येनोक्तं हरिच्यक्षरद्वयम् अश्वमेधैर्महायज्ञैः ये वाजपेयशतैरपि इष्टं स्यात्तेन येनोक्तं हरित्यक्षरद्वयं बद्धपरिकरस्तेन मोक्षाय गमनं प्रति सकृदुच्चारितं येन हरित्यक्षरद्वयौ हर्यष्टकमिदं पुण्यं प्रातरुद्धाय पठेत् आयुष्यं बलमारोग्यं यशो वृद्धिश्रियावहौ प्रह्लादेन कृतौ स्तोत्रं दुःखसागरशोषणम् यः पठेत् स नरो याति तद्विष्णो परमौ पदम् हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि सहत्येव हि पावकः स गङ्गा सगया सेतुः सकाशी स च पुष्करम् गिह्वाग्रे वर्तते यस्या वारणास्यां कुरुक्षेत्रे नैमिषारण्य एव च सत्कृतं तेन येनोक्तम् हरिच्यक्षरद्वयं पृथिव्यां यानि तीर्थानि पुण्यन्यायतनानि च प्राप्तानि तानि येनोक्तम् हरित्यक्षरद्वयम् गवां कोटिसहस्राणि हेमकन्या शतानि च चा। दत्तं चात्तेन ये येनोक्तौ हरिच्यक्षरद्वयौ ऋग्वेदोधयजुर्वेदः सामवेदोऽप्यधर्मणः अधीतस्तेन येनोक्तौ हरिच्यक्षरद्वयौ अश्वमेधैर्महायज्ञैः वाजपेयशतैरपि इष्टं शात्तेन येनोक्तं हरित्यक्षरद्वयं बद्धपरिकरस्तेन मोक्षाय गमनं प्रति सकृदुच्चारितं येन हरित्यक्षरद्वयं हर्यष्टकमिदं पुण्यं प्रातरुद्धाय पठेत् आयुष्यं बलमारोग्यं यशो वृद्धिश्रियावहौ प्रह्लादेन स्तोत्रम् दुःखसागरशोषणम् यः पठेत् स नरो याति तद्विष्णो परमौ पदम् हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो महत्येव हि पावकः स गङ्गा सगया सेतुः सकाशी स च पुष्करम् गिह्वाग्रे वर्तते यस्या वारणास्यां कुरुक्षेत्रे नैमिषारण्य एव च सत्कृतं तेन येनोक्तम् अरित्यक्षरद्वयं पृथिव्यां यानि तीर्थानि पुण्यन्यायतनानि च प्राप्तानि तानि येनोक्तम् अरित्यक्षरद्वयम् कवां कोटिसहस्राणि हेमकन्याशतानि च चा। दत्तं चात्तेन येनोक्तौ हरिच्यक्षरद्वयौ ऋग्वेदोधयजुर्वेदः सामवेदोऽप्यधर्मणः अधीतस्तेन येनोक्तौ हरिच्यक्षरद्वयौ अश्वमेधैर्महायज्ञैः वाजपेयशतैरपि इष्टं शात्तेन येनोक्तं हरित्यक्षरद्वयं बद्धपरिकरस्तेन मोक्षाय गमनं प्रती सकृदुच्चारितं येन हरित्यक्षरद्वयं हर्यष्टकमिदं पुण्यं प्रातरुद्धाय य पठेत् आयुष्यं बलमारोग्यं यशोवृद्धिश्रियावहौ प्रह्लादेन कृतं स्तोत्रम् दुःखसागरशोषणं यः पठेत् स नरो याति तद्विष्णो परमौ इति श्रीहरि सम्पूर्णम्